विचाराकारा तद्विचाराकारा ब्रह्ममीमांसा न आरम्भणा तदर्थबुद्ध्युत्पत्तिदर्शनात् शब्दार्थयोः सम्बन्धान्तरादर्शनात् संकेतयितृपुरुषाज्ञानाच्च बोध्यबोधकभाव एव शब्दार्थयोः सम्बन्धः इति निश्चिन्वानानां परिनिष्पन्नेऽर्थे शब्दस्य बोधकत्वावधारणं सम्भवतीति ब्रह्मणि वेदान्तवाक्यानां प्रामाण्यात् तदर्थविचाराकारा ब्रह्ममीमांसा आरम्भणीया इति सूत्रार्थस्थो अथ इति आनन्तर्ये अतः इति च वृत्तस्य हेतुभावे ब्रह्मणो जिज्ञासा ब्रह्मजिज्ञासा ज्ञातुम् इच्छाजिज्ञासा इच्छायाः इष्यमाणप्रधानत्वादिष्यमाणं ज्ञानम् इह अभिप्रेतं पूर्ववृत्तात् अल्पास्थिरफलकेवलकर्माधिगमादनन्तरं ततएव हेतोः अनन्तस्थिरफलब्रह्माधिगमः कर्तव्यः इति जिज्ञासाधिकरणम्। प्रथमाध्यायस्य प्रथमपादस्य द्वितीयम् अधिकरणं जन्माद्यधिकरणं जन्माद्यस्येतः इति इदमपि एकसूत्रात्मकम् अधिकरणं। तदादौ अस्य अधिकरणस्य पारायणं तैत्तिरीयके यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति इति तद्विजिज्ञासस्व तद्ब्रह्मेति इत्येतद्वाक्यं विषयः। किमेतत् जिज्ञास्यतया प्रतिज्ञातं ब्रह्म जगज्जन्मादिकारणतया लक्षणतः प्रतिपादयितुं शक्नोति न वा इति संशयः। न शक्नोति इति पूर्वः पक्षः। कुतः? जगज्जन्मादीनाम् उपलक्षणतया विशेषणतया वा ब्रह्मलक्षणत्व असम्भवात्। उपलक्षणत्वे हि उपलक्ष्यस्य आकारान्तरयोगः अपेक्षितः न चेह तदस्ति। अतः उपलक्षणत्वं न सम्भवति। विशेषणत्वेपि अनेकविशेषणविशिष्टतया अपूर्वस्य एकस्य प्रतिपादकत्वं न सम्भवति। विशेषणानां व्यावर्तकत्वेन विशेषणबहुत्वे ब्रह्मबहुत्वप्रसक्तेः राद्धान्तस्तु एकस्मिन् अविरुद्धानां विशेषणानाम् अनेकत्वेपि श्यामत्वयुवत्वादिविशिष्टदेवदत्तवत् जगज्जन्मादिविशिष्टं ब्रह्म एकमेव विशेष्यं भवति। उपलक्षणत्वे जन्मादिभिः उपलक्ष्यस्य ब्रह्मशब्दावगतबृहत्वाद्याकाराश्च सन्तीति। उपलक्षणत्वे ब्रह्मादिभिः जन्मादिभिरुपलक्ष्यस्य ब्रह्मशब्दावगतबृहत्वाद्याकाराश्च सन्तीति जगज्जन्मादिकारणं ब्रह्म इति लक्षणतः प्रतिपादयितुं शक्नोति इति सूत्रार्थः। अस्य विविधविचित्रभोक्तृभोग्यपूर्णस्य जगतः यतः जन्मादि तत् ब्रह्म इति प्रतिपादयितुं शक्नोति एतद्वाक्यम् इति जन्माद्यधिकरणम्। अत्यन्तैः सरलैः एव वाक्यैः एतदधिकरणार्थः संगृह्य उपपादितः भाष्यकारैः वेदान्तदीपे। एकरीत्या प्रत्येकस्य अधिकरणस्य दीपरूपेण प्रदीपरूपेण अर्थः प्रकाशितः। यद्यपि तत्तदधिकरणस्य विशेषार्थाः भाष्ये निगद्यन्ते, परन्तु इदानीं दीपेऽस्मिन् संग्रहरूपेऽस्मिन् ग्रन्थे स्थूलरूपेण प्रत्येकस्य अधिकरणस्य अर्थः यथा अस्माभिः बालैः अपि आशु अनायासेन अधिगन्तुं
शक्येत तथा संगृह्य उपपादितः। साक्षात् अस्य अधिकरणस्य विषयवाक्यं तु तैत्तिरीयोपनिषदः वाक्यम्, अतः तद्वाक्यप्रघट्टमेव उपादाय दर्शयति। यतो वा इमानि भूतानि जायन्ते ये न जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्तीति तद्विजिज्ञासस्व तद्ब्रह्मेति इति। इमानि भूतानि यतः जायन्ते, जातानि इमानि भूतानि येन जीवन्ति। जातानि इमानि भूतानि यत् प्रयन्ति अभिसंविशन्ति तत् विजिज्ञासस्व। तस्यैव जिज्ञासा कर्तव्या। तद्विषयकमेव तद्विषयिकामेव जिज्ञासां त्वं कुरुष्व। तज्ज्ञातुमिच्छां प्रकाश्य तत्र प्रवृत्तिः भवति चेत् तदेव अधिगन्तुं पूर्णं प्रयासं करोति चेत् भवान् तत् अवगन्तुं शक्नोति। यदवगच्छति तदेव ब्रह्म, तद्ब्रह्मेति। तद्विजिज्ञासस्व तद्ब्रह्म इति स्पष्टम् उपपादनं करोति उपनिषत्। इदानीं पूर्वतन अधिकरण अर्थसंग्रहस्य आधारेण ब्रह्मजिज्ञासा कर्तव्या इत्यभूत्। नाम वेदान्तवाक्यानां ब्रह्मणि प्रामाण्यात् तद्विचाररूपेण विद्यमाना ब्रह्ममीमांसा आरम्भणीया। शास्त्रं तु आरब्धव्यमेव, अतः ब्रह्ममीमांसा कर्तव्या। ब्रह्मविचारः इत्यर्थः, ब्रह्मविचारः। ज्ञातुमिच्छा तद्विषयिका भवति, अतः तद्विषये विचारः प्रवृत्तः भवति। तद्विचारः कर्तव्यः इति चेत् तदानीं सर्वप्रथमं ब्रह्म किम् इति तु अवगन्तव्यं। ब्रह्मविचारस्य आरम्भः एव ब्रह्मतत्त्वस्य लक्षणतः अधिगमनादेव खलु आरब्धं भवति। अतः सर्वप्रथमं ब्रह्मलक्षणं किम् इत्येवं रूपेणैव भवति। तदर्थमेव इदं वाक्यमागतं। यतः इमानि परिदृश्यमानानि भूतानि जायन्ते यतः जीवन्ति, अन्ते यत् इदं ब्रह्मतत्त्वमेव प्रविशन्ति तद्ब्रह्म, अतः तद्विजिज्ञासस्व इति। अस्य विचित्ररूपेण विविधरूपेण च विद्यमानस्य प्रपञ्चस्य उत्पत्तिकारणं, स्थितिकारणं, लयकारणं च यद्वर्तते तद्ब्रह्म इत्येवं रूपेण उपपादयति। तदानीं जगज्जन्मस्थितिकारणं ब्रह्म इत्येवं रूपेण अभूत्। ब्रह्मतत्त्वस्य लक्षणतः अधिगमनं शक्यं वा न वा इति सर्वप्रथमः संशयः तत्र उदेति। लक्षणतः अधिगन्तव्यं चेत् तत् असाधारणधर्मरूपलक्षणं भवेत्। अन्यत्र कुत्रापि नास्ति तत्तादृशलक्षणेन तस्य अधिगमनं कर्तव्यं भवति। अतः वदति किमेतत् जिज्ञास्यतया प्रतिज्ञातं ब्रह्म। पूर्वतन अधिकरणे जिज्ञास्यम् इत्येवं रूपेण उक्तं खलु।
विचारणीयम् इत्येवं रूपेण मीमांसनीयम् इत्येवं रूपेण उक्तं यद् ब्रह्म वर्तते प्रतिज्ञातं ब्रह्म तत् जगज्जन्मादिकारणतया जगज्जन्मस्थिति हेतुत्वेन रूपेण इदमेव तस्य लक्षणं जगज्जन्मस्थितिकारणत्वम् इत्येतदेव खलु लक्षणं लक्षणतः प्रतिपादयितुम् इदं ब्रह्मतत्त्वं शक्नोति उत न इति संशयः यत् शक्नोति इत्येवं रूपेण सिद्धान्तिनाम् अभिप्रायः न शक्नोति इत्येवं रूपेण पूर्वपक्षिणाम् अभिप्रायः तर्हि न शक्नोति इत्येवं वदतां पूर्वपक्षिणां युक्तिः का परन्तु वाक्यत्व अस्ति एव खलु तत्र चेत् ते वदन्ति जगज्जिन्मादीनां कारणत्वेन रूपेण वा उपलक्षणत्वेन रूपेण वा नाम असाधारणलक्षणत्वेन रूपेण वा उपलक्षणत्वेन रूपेण वा अवगन्तव्यम् लक्षणम् उपलक्षणं शब्दं पश्यन्तु तत्रैव अस्ति एकं तत्त्वम् अधिगन्तव्यं चेत् तत् लक्षणतः अधिगन्तव्यम् अथवा उपलक्षणतः लक्षणतः अधिगन्तव्यम् लक्षणम् इति भवति चेत् असाधारणधर्मः उपलक्षणमिति चेत् सः असाधारणधर्मो न भवति लक्षणस्य समीपं भवति उपलक्षणम् उपसमीपे लक्षणस्य समीपम् इत्यर्थः लक्षणमेवं रूपेण न भवति यथा अयं केदारः कस्य केदारः इति चेत् कृषिक्षेत्रम् अयं केदारः कस्य एवं मास्तु देवदत्तस्य केदारः कः अथवा रामप्रियस्य केदारः कृषिक्षेत्रं किम् अत्र इति चेत् तदानीं वदति तत्र पश्यतु इदानीम् एकः काकः तत्र उपविष्टः खलु स एव तत्र देवदत्तस्य अथवा रामप्रियस्य केदारः इत्येवं रूपेण वदति परन्तु तत् लक्षणं नास्ति तत् उपलक्षणं तद् काकः इदानीं तत्र अस्ति काकस्य वृत्तित्वमेव तस्य असाधारणं लक्षणम् इत्येवं रूपेण वक्तुं न शक्यते तत् लक्षणस्य समीपं भवति तस्य केदारः कः इत्येवं रूपेण वक्तव्यं चेत् तदीयं क्षेत्रं स एव तत्र कृषिकार्यं करोति अथवा तदीयाः भृत्याः कुर्वन्ति तत्र उत्पद्यमानं धान्यादिकं सर्वमपि तदधीनं भवति तत्स्वामित्वे भवति तत्क्षेत्रमपि पूर्णरूपेण तत्स्वामित्वे भवति इत्येवं रूपेण आवेदयितुं तत्पत्रमपि भवति तदानीं तत् असाधारणलक्षणं भवति परन्तु काकस्य वृत्तित्वम् इत्यादिकं तु अथवा यत्र अयम् आम्रवृक्षः वर्तते स एव तस्य केदारः इत्येवं रूपेण आम्रवृक्षस्य वृत्तित्वादिकं तु सर्वथा तदधीनत्वेन रूपेणैव असाधारणधर्मरूपत्वेन रूपेणैव भवति इति तु वक्तुमेव न शक्यते अतः सः उपलक्षणरूपेण भवति लक्षणरूपेण न भवति इदानीं ब्रह्मतत्त्वमपि अधिगन्तव्यम् इति चेत् अधिगन्तव्यम् इति चेत् ज्ञातव्यम् इत्यर्थः ज्ञातव्यम् इति चेत् लक्षणतः ज्ञातव्यम् अथवा उपलक्षणतः ज्ञातव्यम् लक्षणतः अपि ज्ञातुं न शक्यते उपलक्षणतः अपि ज्ञातुं न शक्यते अतः इदं ब्रह्मतत्त्वं जिज्ञास्यमेव न भवति अथवा लक्षणतः अधिगन्तुं शक्यमेव न भवति इति पूर्वपक्षिणाम् आशयः उपलक्षणतया किमर्थं न ज्ञातुं शक्यते लक्षणत्वेन रूपेणापि कथं किमर्थं न ज्ञातुं शक्यते चेत् तद्वक्ति उपलक्षणत्वे हि उपलक्ष्यस्य आकारान्तरयोगः अपेक्षितः न च इह तदस्ति अतः उपलक्षणत्वं न सम्भवति पश्यन्तु उपलक्षणम् एकम् उपलक्ष्यम् एकम् काकः उपलक्षणं लक्ष्यं तु केदारः अस्ति
तत्कृते उपलक्षणमिति वक्तव्यं चेत् काकः इत्युच्यते। तदानीम् उपलक्ष्यः केदारः, केदारस्य कृते एकः आकारान्तरः अपेक्षते। केदारः इति चेत् किं? केदारः इति चेत् तत्र मृत्तिकाभिः भूयिष्ठम् एकं क्षेत्रं, तत्र कश्चन स्थानविशेषः भवति यत्र बीजादिकम् उप्यते चेत्, जलादिकं तत्र योज्यते चेत् तत् स्थाने सस्यम् अभिवृद्धं भवति। अभिवृद्धं सस्यं यद्भवति तस्मात् बीजादिरूपेण, धान्यादिरूपेण, फलादिरूपेण तत्र फलस्य उपलब्धिः भवति इति उच्यते। तत्तादृशः कश्चन आकारान्तरविशेषः अस्ति। तादृश आकारान्तरविशेषेण विशिष्टस्य केदारस्य उपलक्षणं काकः, उपलक्षणम् आम्रवृक्षः, उपलक्षणम् अन्यः कोऽपि यत्र अयं सारसः नाम सारसपक्षिः इति उच्यते चेत् सः। इदानीं ब्रह्मतत्त्वम् उपलक्ष्यं, तस्य लक्षणमुच्यते उपलक्षणत्वेन रूपेण इति। तर्हि ब्रह्मतत्त्वस्य एकम् अपरम् आकारान्तरं सिद्धं चेत् तदानीं तत्कृते इदम् उपलक्षणम् इति वक्तुं शक्यते। तस्य किमपि आकारान्तरमेव न सिद्धं चेत् इदं जगज्जन्मादिकारणत्वम् इत्याकारकम् उपलक्षणं कथं भवति? अतः आकारान्तरस्य उपलक्षणत्वे आकारान्तरस्य अपेक्षितत्वात्, आकारान्तरस्य नाम अन्यस्य आकारस्य अत्र न सिद्धत्वात्, असिद्धत्वात्, अनुपलभ्यमानत्वात् तादृशस्य ब्रह्मतत्त्वस्य इदम् उपलक्षणं भवति जगज्जन्मादिकारणत्वम् इति वक्तुं न शक्यते। अस्तु, जगज्जन्मादिकारणत्वं लक्षणमेव भवतु, उपलक्षणं मास्तु। लक्षणमिति चेत् किं? तस्य असाधारणधर्मः जन्मादिकारणत्वम् इत्युच्यते। तदानीं जन्मकारणत्वं, स्थितिकारणत्वं, लयकारणत्वम् इत्येवं रूपेण भवति। तर्हि इदमेव विशेषलक्षणम् इति चेत् असाधारणधर्मः, असाधारणधर्मः इति चेत् तस्य धर्मः इति चेत् तस्य विशेषणम् इत्येवं रूपेण भवति। यदि ब्रह्मतत्त्वस्य कृते इदं विशेषणरूपं किम्? उत्पत्तिकारणत्वं, स्थितिकारणत्वं, लयकारणत्वं, कस्य? प्रपञ्चोत्पत्तिकारणत्वं, प्रपञ्चस्थितिकारणत्वं, प्रपञ्चलयकारणत्वम् इत्याकारकमेव तस्य लक्षणं, तस्य असाधारणः धर्मः, तस्य विशेषणम् इत्येवं रूपेण उच्यते। तर्हि विशेषणानां बहुत्वे ब्रह्मबहुत्वप्रसङ्गः। लयकारणं ब्रह्म, स्थितिकारणं ब्रह्म, उत्पत्तिकारणं ब्रह्म इत्येवं रूपेण ब्रह्मत्रयप्रसक्तिः। तदपि केचन वदन्ति अपि जगतः उत्पत्तिकारणत्वेन रूपेण विद्यमानः ब्रह्मा सृष्टिकर्ता, स्थितिकारणत्वेन रूपेण विद्यमानः विष्णुः स एव नारायणः, एवञ्च लयकारणत्वेन रूपेण विद्यमानः सः शिवः, सदाशिवः इत्येवं रूपेण ब्रह्मत्रयं कारणत्रयाणाम् उपस्थितिं केचन तु ब्रुवन्त्येव। एवं रूपेण विशेषणत्वेन रूपेण नाम लक्षणत्वेन रूपेण असाधारणधर्मरूपेण उच्यते चेत् विशेषणबहुत्वात् ब्रह्मबहुत्वप्रसक्तिः अपि भवति। अतः इदं ब्रह्म विशेषणतया अपि अवगन्तुं न शक्यम्, उपलक्षणतया अपि अवगन्तुं न शक्यं। ब्रह्म अधिगन्तुं न शक्यं भवति लक्षणतः उपलक्षणतः वा इति पूर्वपक्षिणाम् आशयः। तदेव अत्र सरलरूपेण सङ्गृह्य उपपादयति। उपलक्षणत्वे हि उपलक्ष्यस्य आकारान्तरयोगः, आकारान्तरयोगः चेत् आकारान्तरसम्बन्धः अपेक्षितः, अन्यः कश्चन आकारविशेषः अपेक्षितः। यथा केदारस्य कृते एकः आकारान्तरविशेषः वर्तते, काकः तु उपलक्षणम्। आकारान्तरमिति चेत् तस्य कृते कृषिक्षेत्रं खलु, कृषिक्षेत्रस्य कृते एकः आकारः भवति। सस्यवृद्धिस्थानं, मृत्तिकाभिः भूयिष्ठं स्थानं,
जलस्रावादिकं तत्र अधिकरूपेण भवति तत्र बीजादीनां वपनं कर्तुं शक्यते गुप्यते चेत् तस्मात् सस्यम् अभिवृद्धं भवति एतादृशयोग्यता परिपूर्तिविशिष्टं स्थानं केदारः तस्कृते एकः आकारान्तरविशेषः वर्तते इदं गृहं तु केदाररूपेण भवितुं नार्हति इदं तु पाषाणमयम् अत्र किमपि बीजादीनां वपनमपि न शक्यम् उप्यते चेत् तदभिवृद्धमपि न भवति तत्र तु आकारान्तरं सिद्धं आकारान्तरेण सिद्धस्य तस्य केदारस्य अयं काकः उपलक्षणरूपेण भवति अतः उपलक्षणं भवति चेत् आकारान्तरेण सिद्धिः अपेक्षिता अत्र तु आकारान्तरेण सिद्धिः नास्ति अतः ब्रह्मतत्त्वस्य कृते इदं जन्मादिकारणत्वम् उपलक्षणं भवति इति वक्तुं न शक्यते जन्मादिकारणत्वं चेत् जन्मकारणत्वं स्थितिकारणत्वं लयकारणत्वम् उपलक्षणरूपं भवितुं नार्हति असाधारणधर्मरूपं भवति वादि चेत् अतः वदति विशेषणत्वेपि नाम असाधारणधर्मत्वे धर्मरूपत्वेपि अनेकविशेषणविशिष्टतया जन्मकारणत्वं स्थितिकारणत्वं लयकारणत्वम् इति अनेकविशेषणविशिष्टतया अपूर्वस्य एकस्य प्रतिपादकत्वं न भवति भिन्नभिन्नस्य एकस्य प्रतिपादकत्वं भवति प्रतिपादनं भवति किमर्थमिति चेत् विशेषणम् अस्ति खलु विशेषणस्य व्यावर्तकत्वं लक्षणं व्यावर्तयति इति विशेषणं येन व्यावर्त्यते तद्विशेषणं येन जन्मकारणत्वेन स्थितिकारणत्वेन लयकारणत्वेन च विशिष्यते भिन्नः इत्येवं रूपेण उच्यते व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनं लक्षणेन किं भवति इति चेत् असाधारणधर्मकथनेन तस्य इदं लक्षणम् इति चेत् सः एतस्मात् भिन्नः इत्येवं रूपेण व्यवहारादिकमपि कर्तुं शक्यते एवञ्च व्यावृत्तिः भेदः अपि दर्शयितुं शक्यते भेदः व्यवहारः एतद्वयमेव लक्षणस्य प्रयोजनम् इदानीं विशेषणं भिन्नं भवति चेत् भिन्नभिन्नरूपेण व्यावृत्तिः भवति लयकारणं ब्रह्म स्थितिकारणं ब्रह्म तथैव उत्पत्तिकारणं ब्रह्म इत्येवं रूपेण भवति अतः दर्शयति अत्र व्यावर्तकत्वेन विशेषणबहुत्वे ब्रह्मबहुत्वप्रसक्तिः अतः विशेषणत्वेन रूपेणापि तस्य उपपादनं न शक्यम् उपलक्षणत्वेन रूपेणापि उपपादनं शक्यं नास्ति अतः लक्षणतः अपि अधिगन्तुं न शक्यं ब्रह्म उपलक्षणतः अपि अधिगन्तुं न शक्यं ब्रह्म इत्येवं रूपेण प्रबलपूर्वपक्षे प्राप्ते उच्यते राद्धान्तस्तु सिद्धान्तस्तु एकस्मिन् अविरुद्धानां विशेषणानाम् अनेकत्वेपि श्यामत्वयुवत्वादिविशिष्टदेवदत्तवत् जगज्जन्मादिविशिष्टं ब्रह्मैकमेव विशेष्यं भवति विशेषणबहुत्वे ब्रह्मबहुत्वप्रसक्तिः समीचीनं परन्तु अनेकविशेषणविशिष्टमपि एकं भवत्येव खलु श्यामः सुन्दरः युवा लोहिताक्षः देवदत्तः इत्येवं रूपेण वाक्यमस्ति लौकिकव्यवहारवाक्यमिदं श्यामत्वं युवात्वं लोहिताक्षत्वं यद् सौन्दर्यवत्वं सुन्दरत्वम् इति विशेषणचतुष्टयमपि एकस्यैव देवदत्तस्य उच्यते सुन्दरः देवदत्तः युवा देवदत्तः यद् लोहिताक्षः देवदत्तः श्यामः देवदत्तः इति श्यामविशिष्टत्वात् सुन्दरविशिष्टत्वात् लोहिताक्षविशिष्टत्वं सर्वमपि एकस्मिन्नेव उच्यते भिन्नभिन्नः इत्येवं रूपेण नोच्यते यथा एकस्मिन्नेव अनेकविशेषणानां वैशिष्ट्यं सम्भवति तद्वत् अत्रापि अनेकैः विशेषणैः विशिष्टम् इदम् एकं ब्रह्म उत्पत्तिस्थितिलयकारणं ब्रह्म उत्पत्तिकारणं ब्रह्म स्थितिकारणं विष्णुः
लयकारणं महादेवः इत्येवं रूपेण भिन्नविशेष्याणां ग्रहणं नास्ति, विशेष्यस्य एकस्यैव ग्रहणम्, एकस्मिन्नेव विशेष्ये ब्रह्मणि आदिकारणभूते परे ब्रह्मणि अनेकानाम् एतेषां विशेषणानां वैशिष्ट्यं सम्भवति। अतः विशेषणनानात्वेन ब्रह्मनानात्वम् इत्येवं रूपेण अत्र आक्षेपादिकं कर्तुं न शक्यते। अतः उपलक्षणतया किं विशेषणतया एव लक्षणतः एव विशेषणवत्वेन रूपेणैव ब्रह्म अधिगन्तुं शक्यं। केवलं विशेषणविशिष्टत्वेन रूपेण इत्येव न, नाम उपलक्षणतः एव इत्येव न, उपलक्षणतया अपि अधिगन्तुं शक्यं। जगज्जन्मस्थितिकारणत्वेन रूपेण एकः आकारः सिद्धः, तस्यैव ब्रह्मतत्त्वस्य बृहत्त्वविशिष्टत्वेन रूपेण अवगमनं शक्यम्। अथवा ब्रह्म इत्युक्तं चेत् तस्मिन् बृहत्त्वं तु अधिकम् अवगतमेव भवति। बृहत्वादि आकारान्तरविशेषणेन विशेष आकारान्तरेण विशिष्टस्य ब्रह्मतत्त्वस्य तस्य अनेकविशेषणैः उत्पत्तिस्थितिलयकारणत्वेन रूपेण अपि अधिगमनं शक्यम्। आकारान्तरेण विशिष्टस्य इदमुपलक्षणं तदपि सम्भवति। अतः ब्रह्म विशेषणतया उपलक्षणतया च अधिगन्तुं शक्यमेव, नाधिगमनयोग्यम् इति नास्ति। अधिगन्तुं शक्यं, लक्षणतः अधिगन्तुं शक्यम्, उपलक्षणतः अपि अधिगन्तुं शक्यं। शक्यत्वात् इदं ब्रह्म जिज्ञास्यं, जिज्ञास्यम् अत एव ब्रह्मविचारः कर्तव्यः इत्यर्थः। तत् अन्ततो गत्वा तत्र स्थिरं भवति। पश्यन्तु अत्र उपलक्षणं पश्यन्तु। एकस्मिन् अविरुद्धानां विशेषणानि, यदि विशेषणानि विरुद्धानि तर्हि एकस्मिन् न सम्भवति। अविरुद्धानि विशेषणानि तु भवन्त्येव। लोहिताक्षः खण्डो मुण्डः पूर्णशृङ्गः इति भवति चेत् तन्न भवति। किमर्थमिति चेत् खण्डत्वं मुण्डत्वं पूर्णशृङ्गत्वम् एकस्मिन् न सम्भवति। विरुद्धविशेषणानि तानि, अतः एकस्मिन् न सम्भवति। परन्तु इदं तु अविरुद्धं विशेषणम्, एकस्मिन्नेव लोहिताक्षत्वं समपरिमाणत्वम् एवञ्च श्यामत्वं सुन्दरत्वं सर्वं सम्भवति। अतः अविरुद्धानां विशेषणानां समपरिमाणत्वं सृष्टिलय इत्यस्य वैरुध्यं वर्तते वा नास्त्येव खलु। अत एव वदति सृष्टिकारणत्वं स्थितिकारणत्वं लयकारणत्वम् एकस्मिन् सम्भवति इत्यत्र विरोधः एव नास्ति, एक एव कर्तुं शक्नोति। यथा अहमेव एकं घटम् उत्पादयामि, एकम् उपनेत्रम् उत्पादयामि, अहमेव अस्य परिरक्षणमपि करोमि, अहमेव अस्य विनाशमपि करोमि। एकः बालः एकं गृहं निर्माति मृत्तिकाभिः, तस्य किञ्चित् कालं परिरक्षणमपि करोति, अन्ततो गत्वा पूर्णरूपेण तत् पूर्णरूपेण विघटयति। एतदेव खलु बालानां क्रीडा इत्येवं रूपेण उच्यते। एवमेव खलु भगवान् अपि क्रीडारूपेणैव जगज्जन्मस्थितिलयादिकं करोति। तदपि वदन्ति खलु तत्र जलक्रीडावत् इत्येवं रूपेण जलबुद्बुदवत् जगदिदं सृजति, रक्षति, रक्षिष्यति, एवञ्च विनाशयत्यपि इति। जगज्जन्मादिभिः श्यामत्वयुवत्वादिविशेषणविशिष्टदेवदत्तवत् जगज्जन्मादिविशिष्टं ब्रह्म एकमेव भवति विशेष्यम्। उपलक्षणत्वे उपलक्षणमित्येवं रूपेण उच्यते चेत् तदपि सम्भवति। जगज्जन्मादिभिः उपलक्ष्यं ब्रह्म इदं, तस्य आकारान्तरं किं बृहत्वादिकमेव ब्रह्म इति चेत् तदेव लक्षणं तस्य। आकारः एकः, को आकारः? बृहत्वमेव आकारः। बृहत्वात्
ब्रह्मणत्वाच्च ब्रह्म इति खलु उच्यते। अतः ब्रह्मशब्द अवगत बृहत्वाद्याकाराश्च सन्ति तस्य उपलक्ष्यस्य आकारान्तरमपि वर्तते। सन्ति इति जगज्जन्मादिकारणं ब्रह्म लक्षणतः प्रतिपादयितुं शक्नोति। लक्षणतः एव प्रतिपादयितुं शक्नोति, आकारान्तरं वर्तते, अतः उपलक्षणतः अपि प्रतिपादयितुं शक्नोति। आकारद्वयं वर्तते इति वा? एकेन उपलक्ष्यमिति चेत् किम्? आकारान्तरेण प्रतिपन्नस्य अपरः आकारः अत्र वक्तव्यः। उपलक्ष्यस्य आकारान्तरम् अपेक्षितं। यथा केदारस्य आकारान्तरं वर्तते, तस्य उच्यते, एकं लक्षणम् उच्यते किमिति? यत्र अयं काकः इति, यत्र अयम् आम्रवृक्षः इति। आम्रवृक्षस्य वृत्तित्वमेव भवदीयकेदारस्य लक्षणम्। आकारान्तरं किं तस्य कृते? केदारस्य लक्षणं वर्तते तदेव, स्वरूपं वर्तते तदेव। यतो वा इमानि भूतानि इति एवं रूपेण विद्यमानं तत् वर्तते, तत् आकारं। तस्य आकारान्तरं किम् इति चेत् बृहत्वं ब्रह्मणत्वं। बृहत्व ब्रह्मणत्वादिरूपेण आकारान्तरेण विशिष्टस्य ब्रह्मतत्त्वस्य जगज्जन्मादिकारणत्वम् उपलक्षणमपि भवति। अतः इदम् उपलक्षणमपि भवति, एवञ्च असाधारणधर्मः अपि भवति इत्यर्थः इति। अतः इदं लक्षणतः अपि अधिगन्तुं शक्यम्, उपलक्षणतः अपि अधिगन्तुं शक्यम् इत्यर्थः। अस्य प्रतिपादयितुं शक्नोति इत्यर्थः। अतः प्रतिपादयितुं शक्नोति, लक्षणतः प्रतिपादयितुं शक्नोति ब्रह्म इति सिद्धं भवति। तस्य सूत्रस्य अर्थः अस्य जन्माद्यस्य यतः, जन्मादि अस्य जन्माद्यस्य, अस्य नाम पुरतः परिदृश्यमानस्य प्रपञ्चस्य कीदृशस्य? विविधविचित्रभोक्तृभोग्यपूर्णस्य। अस्मिन् जगति किमस्ति? भोक्ता वर्तते, भोग्याः पदार्थाः वर्तन्ते, एवञ्च भोक्तृभोग्यपूर्णस्य, तदपि चित्रविचित्ररूपेण भोक्तारः, चित्रविचित्ररूपेण भोग्याः अपि पदार्थाः अनेकाः विविधाः। एवं रूपेण पूर्णः अयं प्रपञ्चः, इदं जगत्। एवं रूपेण भोक्तृभोग्यपूर्णस्य प्रपञ्चस्य जगतः यतः जन्मादि, यतः जन्मस्थितिलयाः, यतः जन्मस्थितिलयाः तद्ब्रह्म। यतः इति चेत् यस्मात् कारणात्, तदेव ब्रह्म इति लक्षणतः प्रतिपादयितुं शक्नोति एतद्वाक्यं। किं वाक्यं? यतो वा इमानि भूतानि जायन्ते इत्यादि वाक्यं लक्षणतः प्रतिपादयितुं शक्नोति। अतः लक्षणतः प्रतिपत्तुं शक्यते, शक्यत्वात् इदं ब्रह्म अधिगन्तुं शक्यं, जिज्ञास्यं भवति, जिज्ञास्यम्, अतः विचारार्हम्, अतः इदं मीमांसाशास्त्रम् आरम्भणीयम् इति सिद्धं भवति। अथ तृतीयम् अधिकरणं शास्त्रयोनित्वाधिकरणम्। यतो वा इमानि इत्यादिवाक्यमेव विषयः तत्किं जगत्कारणे ब्रह्मणि प्रमाणम् उत न इति संशयः। नैतत्प्रमाणमिति पूर्वः पक्षः अनुमानसिद्धब्रह्मविषयत्वात्। प्रमाणान्तरविषये हि शास्त्रं प्रमाणं जगतः सावयवत्वेन कार्यत्वात् कार्यस्य सोपादानोपकरणसम्प्रदानप्रयोजनाद्यभिज्ञकर्तृकत्वात्
जगन्निर्माणकार्यचतुरः कर्मपरवश परिमितशक्त्यादिक्षेत्रज्ञविलक्षणः सर्वज्ञः सर्वशक्तः सर्वेश्वरः अनुमानादिसिद्ध इति न तस्मिन् यतो वा इमानि भूतानि इत्यादि वाक्यं प्रमाणम् इति। राद्धान्तस्तु जगतः कार्यत्वेऽपि एकदैव एकेनैव कृत्स्नं जगन्निर्मितम् इत्यत्र प्रमाणाभावात् क्षेत्रज्ञानामेव विलक्षणपुण्यानां ज्ञानशक्तिवैचित्र्यसम्भावनया कदाचित् कस्यचित् जगदेकदेशनिर्माणसामर्थ्यसम्भवात् तदतिरिक्तपुरुषानुमानं न सम्भवतीति शास्त्रैकप्रमाणकत्वात् ब्रह्मणः तत्प्रतिपादकत्वेन तस्मिन् यतो वा इमानि भूतानि इत्यादि वाक्यं प्रमाणम्। शास्त्रं योनिः यस्य कारणं प्रमाणं तत् ब्रह्मशास्त्रयोनि प्रमाणान्तरविषयत्वेन शास्त्रैकप्रमाणकत्वात् ब्रह्मणः तस्मिन् यतो वा इमानि इत्यादि वाक्यं प्रमाणम् इति सूत्रार्थः। शास्त्रयोनित्वात् ब्रह्मतत्त्वस्य शास्त्रैकप्रमाणकत्वात् इत्यर्थः। यतो वा इमानि भूतानि इत्यादि वाक्यं तस्मात् ब्रह्म लक्षणतः अधिगन्तुं शक्यम् इत्येवं रूपेण उक्तम्। तदानीम् इदं वाक्यं ब्रह्मणि प्रमाणम् इत्येवं रूपेण सिद्धं भवति। परन्तु इदानीम् एतद्वाक्यमेव विषयरूपेण उपादाय तत्र पुनरपि संशयः उदेति। तत्संशयस्य परिहारार्थम् अस्य अधिकरणस्य आरम्भः भवति। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्म इत्याकारकम् इदमेव वाक्यम् अस्यापि अधिकरणस्य विषयः। जन्माद्यधिकरणस्यापि विषयवाक्यमिदमेव, शास्त्रयोनित्वाधिकरणस्यापि विषयवाक्यम् इदमेव। तत्र ब्रह्म लक्षणतः अधिगन्तुं शक्यम् उत न इति संशयः आसीत्। अत्र ब्रह्म तु लक्षणतः उपलक्षणतः अपि अधिगन्तुं शक्यं, लक्षणतः उपलक्षणतः अपि अधिगन्तुं शक्यं यद् ब्रह्म वर्तते तद्ब्रह्मणि इदं जगत्कारणे यस्मिन् ब्रह्मणि इदं वाक्यं प्रमाणं भवति उत न इति संशयः। वाक्यम् इति चेत् शब्दः प्रमाणं भवति चेत् तदानीं श्रुत्युक्तवाक्यस्य आधारेण इदं ब्रह्म लक्षणतः अधिगन्तुं शक्यम् उपलक्षणतः अपि अधिगन्तुं शक्यम् इत्येवं रूपेण वक्तुं शक्यते। शब्दः कदा प्रमाणं भवति? प्रत्यक्षेण अनुमानेन वा यदि न सिद्धं भवति तदानीं शब्दः प्रमाणम्। प्रत्यक्षेण अनुमानेन वा तत् सिद्धं भवति चेत् तदानीं शब्दस्य आवश्यकता एव नास्ति। जगतः कारणत्वं शब्देन किमर्थं साधनीयम्? अनुमानेनैव साधयितुं शक्यते। प्रत्यक्षेण तु न भवितुमर्हति। ब्रह्म तु अरूपी द्रव्यम्, अतः तस्य प्रत्यक्षेण ग्रहणम् इन्द्रियग्रहणं न भवति, अतः तन्न भवति। तन्नास्ति चेदपि अनुमानेन तु भवत्येव खलु। नैयायिकाः तदेव खलु साधयन्ति। कार्यं कर्तृजन्यं कार्यत्वात्
क्षित्यङ्कुरादिकं कर्तजन्यं कार्यत्वात् घटवत् इत्यादि अनुमानादिकमस्ति। एकमेव अनुमानं न, अनुमाननवकं ते प्रतिपादयन्ति। अनुमाननवकेन परब्रह्म ईश्वरः इत्याकारकः वर्तते इत्येवं रूपेण साधयन्ति। तदेव जगत्कर्ता जगन्निमित्तकारणम् इत्येवं रूपेण च ते साधयन्ति। अतः ईश्वर अस्तित्वे अनुमानमेव प्रमाणं। प्रबले प्रमाणे सति दुर्बलस्य प्रमाणस्य एतस्य ग्रहणं किमर्थं कर्तव्यं? तेपि किं वदन्ति? अनुमानेन सिद्धस्य एतस्य तत्त्वस्य कृते श्रुतिः अपि एतदेव साधयति इत्येवं रूपेण उपपादयन्ति। अतः प्रत्यक्षेणैव सिद्धं चेत् तदानीं शब्दः इदं वाक्यं प्रमाणम् इत्येवं रूपेण किमर्थं स्वीकर्तव्यम्? अतः उपपादयन्ति किं तद् जगत्कारणे ब्रह्मणि इदं वाक्यं प्रमाणम् उत न? नैतत् प्रमाणम् इति पूर्वः पक्षः। किमर्थम् इति चेत् अनुमानसिद्धब्रह्मविषयत्वात्। ब्रह्म तु अनुमानेनैव सिद्धं भवति। तदेव प्रमाणान्तर अविषये हि शास्त्रं प्रमाणं। यदि अन्येन प्रमाणेन प्रबलेन सिद्धं न भवति तदानीमेव खलु शास्त्रं शब्दः प्रमाणं भवति। अतः यतो वा इमानि भूतानि जायन्ते इत्यादीनि वाक्यानि ब्रह्म अस्तित्वे जगत्कारणस्य परमपुरुषस्य अस्तित्वे प्रमाणमेव न भवति। न प्रमाणं शास्त्रं हि प्रमाणान्तर विषये प्रमाणं भवति। जगतः सावयवत्वेन कार्यत्व। जगत् सावयवं तत्तु कार्यं। सावयवं चेत् अवयवैरेव सिद्धं भवति। अवयवः एव तस्य कारणं भवति। अवयवैरेव तत् साधितं भवति। तदर्थं कश्चन चेतनः कर्ता अपेक्षितः। स च चेतनः अहमपि भवितुमर्हामि। अहं तु न समर्थः। अहं तु कदाचित् एकस्य उपनेत्रस्य कारणरूपेण भवितुमर्हामि। सम्पूर्णस्य जगतः विविध विचित्र स्थिरत्रसरूपेण विद्यमानस्य जगतः तु कारणं तु अहं न भवितुमर्हामि। सर्वथा समर्थः कश्चन अपरः मदपेक्षयापि उत्कृष्टः भवेत्। स एव सामान्यः पुरुषः न, सः पुरुषोत्तमः। तदेव कारणं। कार्यस्य पश्यन्तु सावयवत्वेन कार्यत्वात् कार्यस्य स्वोपादानोपकरणसम्प्रदानप्रयोजनाद्यभिज्ञकर्तृकत्वात्। कार्यम् इत्यायाति चेत् तस्य उपादानकारणविषयेपि ज्ञानं भवेत्। तस्य स्वोपादानगोचर स्वोपादान उपकरणकारणं किमिति भवेत्। कस्य उपादानरूपेण विद्यमानस्य सामग्रीविशेषस्य कुत्र सम्प्रदानं क्रियते चेत् किं सिद्धं भवति इत्यपि ज्ञानं भवेत्। यद् सम्प्रदान उपकरण प्रयोजनादि तस्य कार्यस्य सामग्र्याः उपकरणस्य च प्रयोजनं किम्? उत्पन्नस्य कार्यस्य प्रयोजनं कुत्र भवति? उपनेत्रं सिद्धं चेत् दर्शने उपकरणयोग्यं भवति। मोबैल् सिद्धं भवति चेत् तदानीं दूरवाण्यां दूरदर्शने अन्यत्र तस्य उपकरणे नाम प्रयोजनं सिद्धं भवति। एवं तद्विषयं निखिलमपि ज्ञातं भवति चेदेव सः कर्ता भवति। अतः अभिज्ञकर्तृकत्वं सिद्धं भवति। अभिज्ञकर्ता एव तस्य कार्यस्य कर्ता भवितुमर्हति। जगद्रूपस्य कार्यस्य अभिज्ञकर्ता किं भवान् उत अहम् अपरः अन्यः? न कोऽपि एषः समर्थः। मदीयमपि अभिज्ञकर्तृकत्वं परिमितं, भवनीयमपि परिमितं। सर्वथा समर्थस्य एतस्यापि मदपेक्षया किञ्चिदधिकं भवेत्, परन्तु परिमितमेव। परन्तु तस्य सर्वकारणकारणस्य अन्यस्य एकस्य अस्माभिरपेक्षया सर्वथा उत्कृष्टस्य सर्वसमर्थस्य कस्यचित् कर्तुः विना एतद् भवितुमेव नार्हति। अतः परिशेषात्
अन्यः कश्चन कर्ता भवेदेव यः कर्ता स पुरुषोत्तमः स नारायणः स जगज्जन्मादिकारणं सिद्धमेव खलु अनुमानेनैव सिद्धं चेत् किमर्थं शब्दपर्यन्तं गमनं शास्त्रपर्यन्तं गमनम् अतः जगन्निर्माणकार्यचतुरः कर्मपरवशपरिमितशक्त्यादिक्षेत्रज्ञविलक्षणः मयि अपि कर्मपरवशता मयि अपि सामर्थ्यं वर्तते परन्तु अहं मदीयप्रारब्धकर्मादिपरवशः अतः प्रारब्धकर्मादिपरवशत्वात् मयि तत्तादृशं जन्मादि कारणत्वं न सम्भवति जगज्जन्मादि कारणत्वम् अस्मदपेक्षया भिन्ने एव सम्भवति वयं तु परिमितज्ञानिनः क्षेत्रज्ञाः अतः वदन्ति परिमितशक्त्यादि क्षेत्रज्ञाः जीवाः तेभ्यः सर्वथा विलक्षणः अन्यः कः सर्वेश्वरः सर्वज्ञः सर्वशक्तः कश्चन भवेत् सः परिशेषात् कश्चन अनुमानेन सिद्धः इति न तस्मिन् यतो वा इमानि भूतानि जायन्ते इत्यादीनि वाक्यानि प्रमाणं भवति इत्यादि वाक्यं प्रमाणं भवति अतः वाक्यमेव तत्र प्रमाणं न तर्हि तद्वाक्यात् सिद्धं जगज्जन्मादिकारणं ब्रह्म इत्येवं रूपेण कथमुच्यते इति पुनरपि शास्त्रप्रामाण्ये एव संशयः उत्पादितः तत्संशये सति राद्धान्तस्तु जगतः कार्यत्वेपि एकदैव एकेनैव कृत्स्नं जगन्निर्मितम् इत्यत्र प्रमाणाभावात् जगत् कार्यं तत्तु सिद्धं परन्तु इदं कार्यं एकेनैव निर्मितम् एकदैव निर्मितम् इत्यत्र किमपि प्रमाणं नास्ति एकेन निर्मितं मदपेक्षया कश्चन अन्यः एव समर्थः तत्रापि सन्देहो नास्ति तेन इदं चित्रविचित्ररूपेण विद्यमानं प्रपञ्चात्मकं तत्त्वं निर्मितम् इत्युच्यते परन्तु एकदैव एकेनैव कृत्स्नं जगत् कार्यत्वेपि निर्मितम् इत्यत्र प्रमाणाभावात् क्षेत्रज्ञानामेव विलक्षणपुण्यानां ज्ञानशक्तिवैचित्र्यसम्भावनया अपरमपि एकं वक्तुं शक्यते मयापि न शक्यते भवतापि न शक्यते तेनापि न शक्यते परन्तु अस्मदपेक्षया अन्यः कश्चन विचित्रशक्त्यादियुक्तः भवेत् यथा चक्रवर्ती सम्राट् भवति राजानः बहवः वर्तन्ते परन्तु चक्रवर्ती सम्राट् तु सः विचित्रशक्तियुक्तः भवति तदानीमेव सः तत्कार्यं कर्तुं शक्नोति प्रजाप्रभुत्वराष्ट्रे एव एतादृशरूपेण वयं पश्यामः विचित्रशक्तियुक्तत्वं तु भवति चेदपि तस्मिन् भवितुमर्हति इति काचन सम्भावना भूमिः सम्भवति तानां कृते नित्यसूरिणां कृतेपि वर्तते मुक्तानां नित्यसूरिणां कृतेपि तत्तादृशसामर्थ्यविशेषादिकं भवितुमर्हति तेपि भगवदिच्छाधीनाः भवन्ति चेदपि स्वतन्त्राः सर्वज्ञाः सत्यकामाः अतः ज्ञानशक्त्यादि वैचित्र्य संभावनं क्षेत्रज्ञानामेव विलक्षणपुण्यानां कृते नित्यसूरिणां कृते तत्तादृशानां कृते भवितुमर्हति इति संभावना तु अस्ति तदानीं कदाचित् कस्यचित् जगदेकदेशनिर्माणसामर्थ्यसम्भवात् तदानीमपि किं भवति जगन्निर्माणं भवति परन्तु जगदेकदेशनिर्माणसामर्थ्यं तु सम्भवत्येव जगन्निर्माणसामर्थ्यमेव परन्तु जगदेकदेशे निर्माणसामर्थ्यं तु तस्मिन् भवत्येव तद्दृष्ट्या तु ओ स एव सर्वज्ञः स एव जगत्कर्ता स एव जगन्नियामकः इत्येवं रूपेण चिन्तयेत् यथा इदानीं
ब्रह्मादीनां कृते चिन्तयन्ति, शिवादीनां कृते सर्वथा चिन्तयन्ति। स एव स्रष्टा, स एव स्थितिकर्ता, स एव लयकर्ता इत्येवं रूपेणापि वदन्ति। अन्ये केचन तु आधुनिकाः अन्येषां कृते अपि तत्तादृशं वदन्ति, शक्त्यादीनां कृते अपि उपपादयन्ति। अतः तत्तादृशं तु अन्येषां कृते अपि भवितुमर्हति। अतः तत्रापि सम्भावना भूमिः अस्ति। एवञ्च वयं कियद्वा अनुमानेन युक्त्या प्रबलरूपेण चिन्तयितुं शक्नुमः, तत्सर्वमपि अस्मद्बुद्ध्यधीनत्वेन रूपेणैव खलु साधितं भवति। अस्मदपेक्षया अन्यः कश्चन युक्तिशाली कश्चन आगच्छति चेत् तदानीम् एतदपेक्षया भिन्नस्यैव सः कारणत्वम् उपपादयित्वा गच्छति। भवता तु युक्त्या साधितं, मयापि युक्त्या साध्यते, एष एव कर्ता किमर्थं न भवेत्। यथा शिवादीनामपि कर्तृत्वं, शिवादीनामपि जगत्कारणत्वं महादेवादीनामपि सम्भवति। अतः महादेवः एव परं ब्रह्म इत्येवं रूपेणापि वक्तुं शक्नोति। अतः तदानीं वदति तदतिरिक्तपुरुष अनुमानं न सम्भवति इति शास्त्रैकप्रमाणकत्वात् ब्रह्मणः तत्प्रतिपादकत्वेन तद् अतिरिक्तपुरुषानुमानं तद्विना अन्यस्य पुरुषस्य अनुमानं तस्मात् न सम्भवति, तत्रैव स्थिरं भवति। अतः सम्भवति इति तदानीं किं वक्तव्यम्? अन्यत् किमपि प्रमाणं नास्ति, शास्त्रमेव प्रमाणं। शास्त्रे यस्मिन् कारणत्वम् अभिहितं तदेव जगत्कारणं। तस्मादग्रे अन्यत् किमपि प्रमाणमेव न। तत्र शब्दः यत्र प्रमाणं तत्र अनुमानमपि परिमितमेव इत्येवं रूपेण सिद्ध्यति चेत् तदानीं क्लेशः एव नास्ति। अतः स्पष्टयति शास्त्रैकप्रमाणकत्वात् ब्रह्मणः तत्प्रतिपादकत्वेन तस्मिन् ब्रह्मणः जगज्जन्मादिकारणत्वरूप शास्त्रप्रमाणकत्वप्रतिपादकत्वेन यतो वा इमानि भूतानि वाक्यमेव तत्र प्रमाणं। तदाधारेणैव अनुमानादिकमपि प्रमाणम् इत्येवं रूपेण वक्तुं शक्यते। नाम शास्त्रं यद्वदति तदाधारेणैव अनुमानेन साधितं प्रमाणं भवति, अन्यथा अनुमानेन साधितमपि अस्मत्कृते प्रमाणं न भवति इति तात्पर्यम्। शास्त्रं योनिः यस्य कारणं प्रमाणं, शास्त्रं योनिः यस्य तत् शास्त्रयोनि, तत् शास्त्रयोनि इत्यर्थः। प्रमाणान्तर अविषयत्वेन शास्त्रैकप्रमाण अन्येन प्रमाणेन तस्य विषयकत्वमेव न सम्भवति। अतः शास्त्रमेव प्रमाणम्। अतः तस्मिन् यतो वा इमानि भूतानि जायन्ते इत्यादि वाक्यं प्रमाणं भवति इति सूत्रार्थः इति शास्त्रयोनित्वाधिकरणम्। श्रीमते रामानुजाय नमः।